हरि ओम्। देह एव कोशो भक्तिरेव वित्तं, देह एव कोशो भक्तिरेव वित्तं, विवारयद्वारं देव विवारयद्वारं, विवारयद्वारम् अधुना विवारयद्वारम्। सेवते बिडाली दुग्धं लोचने निमील्य, भयं चन्द्रिकायाः किं वै मनसि लुण्ठकस्य, समाभ्यस्तहस्तो नु कथं भवेत् कम्पितोऽयं, विवारयद्वारं देव विवारयद्वारं, विवारयद्वारम् अधुना विवारयद्वारम्। दिवा भवति कार्यं पुण्यं तथा तमसि पापं, भवति निजं प्रत्येकस्य करे कार्यमानम्, कथं लोकसेवा कार्यं दुष्टजनैर्भाव्यं, विवारयद्वारं देव विवारयद्वारं, विवारयद्वारम् अधुना विवारयद्वारम्। स्वार्थ एष भित्तो नद्ध काचमुकुर एव, भवति निजा प्रतिमा एव वैरिणी निजैव, पदे पदे ह्यपराधानां मनो निरुध्येत, विवारयद्वारं देव विवारयद्वारं, देह एव कोशो भक्तिरेव वित्तं, देह एव कोशो भक्तिरेव वित्तं, विवारयद्वारं देव विवारयद्वारं, विवारयद्वारम् अधुना विवारयद्वारम्।